अथर्ववेदपरमात्मने नमः ॐ श्रीगणेश अथर्वशीर्षम् व्याख्यास्यामः ॐ लम् नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अव श्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोर्ध्वात्ताद् अवाधरात्ताद् सर्वतो माम् पाहि पाहि समन्तात् त्वङ्वाङ्मयस्त्वञ्चिन्मजः మానందమయస్ బ్రహ్మమయ సచ్చిదానంద్విదీయోసిం ప్రత్యక్షసి న్యో విజ్ఞానమోసిం జగదిదం థత్తో జాజతేదం త జగదిదం యజిలజమేష్యతిం జగదిదం యజి ప్రత్యేతి ూమిప అనలో అనిలోభ తం చరి వాక్పదాని త్వం త్వం ం గుణత్రం దేహత్రం కాళత్రూలాధారే స్థిత నిత్యం ్రహ్మాం విష్ణుస్వం రుద్రస్వం ఇంద్రస్వం వాయుస్వం సూర్యస్వం చంద్రమాస్వం బ్రహ్మ ఓ